தசகம் 36 பரசுராம சரிதம். சர்வத்ர கோவிந்த நாம சங்கீர்த்தனம். கோவிந்தா கோவிந்தா. அத்ரே புத்ரதயா புராத்வம் அனசூயாயாம் he தத்தாபிதோ ஜாத சிஷ்ய நிபந்த தந்திரிதமனாஸ் சஸ்தரன் காந்தயா दृष्टो भक्ततमेन गेहयमही पालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददित स्वेनैव चान्ते वदम्। सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतम् ब्रह्मदेशितदाखिलं नृपकुलम् हन्तुं च भूमेर्बरम्। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेश्वरजः पित्रोरधा सम्मदम्। लब्धाम्नाय गणचतुर्दशवया गन्धर्वराजे मनाग् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया। ताताज्ञातिगसोदरैः सममिमान् छित्त्वा तसान्तात् पितुः तेषां जीवनयोगमापितवरं माता च ते दाद्वरान्। पित्रा मातृमुदेस्तवाहृतवियद् धेनोर्निजादाश्रमात् प्रस्थायात भृगोर्गिरा हिमगिरा आराध्य गौरीपतिम्। लब्ध्वा तत्परशुं तदुक्तदनुज छेदी महास्रादिकम् प्राप्तो मित्रमता कृतव्रणमुनिम् प्राप्यागम स्वाश्रमम्। आकेटोपगतोऽर्जुनः सुरगवी सम्प्राप्त सम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः। गां क्रेतुं सचिवं न्ययुङ्क्त कुधिया तेनापि रुन्दन्मुनि प्राणचेपसरोषगो हतचमू चक्रेण वत्सो वृतः। शुक्रोज्जीविततातवाक्यचलित क्रोधोत्तसख्या समम् बिभ्रद्यातमहोदरोपनिहितम् चापं कुटारं शरान्। आरूढः सह वाहयन्त्रिकरतम् माहिष्मतीमाविशन् वाग्भिर्वत्समदासुषिक्षितिपतौ सम्प्रास्तुथा सङ्गरम्। पुत्राणामयुतेन सप्तदशभिः चाक्षौहिणीभिर्मह सेनानीभिरनेकमित्रनिवहैर्व्याजृम्भितायोदनः। सद्यस्तत्ककुठारबाणविदलन् निःशेषसैन्योत्करो भीतिप्रद्रुतनष्टशिष्टतनयः त्वामापतद्हेहयः। लीलावारितनर्मदा जनवल लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रम् निरुन्दन् अमुम्। चक्रे तय्यत वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चित सर्वदोषमवधि सोगात् परं ते पदम्। भूयोमर्षितहेकयात्मजगणैस्ताते हते रेणुकाम् आज्ञानां हृदयं। निरीच बहुशो घोरां प्रतिज्ञां वदन्। ध्यानानीतरतायुधस्त्वमकृता विप्रदृगक्षत्रियान् दिक्चक्रेषु कुठारयन् विशिकयन् निक्षत्रियां मेदिनी। तातोज्जीवनकृन्नृपालककुलम् त्रिसप्त कृत्वो जयन् सन्तप्यात समन्त पञ्चकमः रक्तहृदौगे पितॄन्। यज्ञे स्वामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निगणिष्यतीति शमितो युद्धात् कुमारैर्भवान्। न्यस्यास्त्राणि महेन्द्र भूभृति तपः तन्वन् पुनर्मज्जिता गोकर्णावधि सागरेण धरणे दृष्ट्वार्तितस्तापसैः। व्याते श्वासधृता नलास्त्रचकितम् सिन्धुं श्रुवक्षेपणात् उत्सार्यो धृतकेरलो भृगुपते वातेश संरक्ष माम्। सर्वत्र गोविन्दनाम सङ्कीर्तनम्। गोविन्दा गोविन्दा।